द्वितीयः प्रश्नः सुभाषितम्। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणकण्ठेषु रत्नसंज्ञा विधीयते। पदच्छेदः पृथिव्यां त्रीणि रत्नानि जलम् अन्नं सुभाषितं मूढैः पाषाणकण्ठेषु रत्नसंज्ञा विधीयते। अर्थः पृथिव्यां त्रीणि रत्नानि सन्ति, तानि जलम् अन्नं सुभाषितम् इति त्रीणि रत्नानि। मूढैः पाषाणकण्ठम् एव रत्नसंज्ञा इति वदन्ति। सन्धिः अनुस्वारसन्धिः। पदस्य अन्ते मकारः तदनन्तरं व्यञ्जनाक्षरम् आगच्छति तर्हि मकारस्य स्थाने अनुस्वारः आदेशः भवन्ति। पृथिव्यां प्लस् त्रीणि मकारस्य स्थाने अनुस्वारः आगच्छति। पृथिव्यां त्रीणि। अन्नं प्लस् सुभाषितम्, अन्नं सुभाषितं। मकारस्य स्थाने अनुस्वारः आदेशः भवन्ति। धन्यवादः।